विश्वरूपगोसं विभावसो वस्त्रं वसुम्यामि। एक बार जल वस्त्रान्ते आचमनीयं जलं समर्पयामि। ॐ सुधबालः सतसुधबालमणिगणसुस्नः श्वेतः श्वेताक्षोरुणस्ते रुद्राय वसुपतये गणया वा अवलिता रौद्राणभौरूपा पार्जन्यः सपुष्पचन्दनम्। ॐ त्वां मन्द्रवाय गणस्तामिन्दस्तां बृहस्पतेः त्वामोघदेशो मो राजा विद्वान् क्षमाद्यमुच्यतः। अक्षतम् अलङ्कारं समर्पयामि। अक्षन्नमी वदन्तः प्रिया अधोगद अस्तोगद शुभां प्रविष्टयामि योजानिन्द्रति हरि पुष्पं पुष्पमाल्यां समर्पयामि। ॐ या ओखति प्रतिमोदं पुष्पवतेः प्रशोवरि स्म इव सचित्वरि विरुद्धवारिष्टमः दुर्वान् पुरां समर्पयामि। ॐ काण्डात् काण्डात् पडुहन्ति परुगः परुगस्परि एवाणो द्रवे प्रतनो सहस्रेण शतेन च नानाप्रकारद्रव्याणि समर्पयामि। अबीरं गुलालं समर्पयामि। ॐ अहिरेव स्नानप्रमोद्रव्याणि समर्पयामि। सिन्दूरपुष्पं पायामि। धूपं आघ्रापयामि। प्रत्यक्षदीपं दर्शयामि। ॐ माधोरसगर्भधरवन्तं जोष्मादितं धर्मयं वयं दुर्वामः देवानामसि धूपादीपान्ते हस्तो प्रक्षालनं। नैवेद्यं नैवेद्यं।